ये आकाशवाणी दिल्ली है। लीजिए सुनिए माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद। मम प्रियाः देशवासिनः, नमस्कारः। मन की बात इत्याख्यस्य एकस्मिन् नूतने प्रकरणे भवद्भिः सर्वैः सह मिलित्वा मम अत्यन्तं हर्षः जायते। इदानीं मध्ये निर्वाचन व्यग्रता आसीत्, परं भवतां पत्रैः सन्देशैश्च अहं परस्परं राष्ट्रवासिनां च उपलब्धीनां विषये स्वानन्दं संव्यभजम्। अस्यां वार्तायां मन की बात इत्यस्य आरम्भः राष्ट्रस्य तादृश्याः एव एकस्याः महत्याः उपलब्धेः उल्लेखेन कुर्मः। सखायः, भारतदेशेन विज्ञानं सदा राष्ट्रस्य प्रगत्या सह सम्बद्धं दृष्टम्। अनेनैव चिन्तनेन साकम् अस्माकं वैज्ञानिकाः नागरपरमाणुकार्यक्रमं प्रवर्धयन्ति। तेषां प्रयत्नैः अयं कार्यक्रमः राष्ट्रनिर्माणे महत्वपूर्णं योगदानं करोति। अनेन अस्माकं औद्योगिकवृद्धिः, ऊर्जाक्षेत्रम्, आरोग्यक्षेत्रं च बहूनि लाभान्वितानि अभवन्। कृषिक्षेत्रादारभ्य आधुनिक नवोन्मेषकारिभ्यः अपि भारतस्य नागर परमाणु कार्यक्रमः महान्तमुपकारं कृतवान्। सखायः, अल्पदिनपूर्वमेव अस्माकं परमाणुवैज्ञानिकाः अन्यया महत्या उपलब्ध्या भारतस्य गौरवं वर्धितवन्तः। तमिलनाडुराज्यस्य कलपक्कम स्थले तीव्र प्रजनक परमाणु प्रतिकर्तृता क्रिटिकलिटी इति अवस्थां प्राप्तवती। वस्तुतः क्रिटिकलिटी नाम सा अवस्थास्ति यस्यां प्रतिकर्ता प्रथमवारं स्वयं संवहमान परमाणु श्रृंखला प्रतिक्रियायां सफलतां प्राप्नोति। अस्याः अवस्थायाः तात्पर्यमस्ति प्रतिकर्तुः संचालनचरणे प्रवेशः इति। भारतस्य परमाणूर्जा यात्रायाम् एषः ऐतिहासिकः प्रतिमानस्तम्भः अस्ति। अधिकं महत्वपूर्णं तु एतत् यदयं परमाणु प्रतिकर्ता पूर्णतया स्वदेशीय प्रौद्योगिक्या निर्मितः अस्ति। सखायः, एषः प्रजनक प्रतिकर्ता इति कुतः उच्यते? अस्यापि एकं कारणमस्ति। अयं तादृशः तन्त्रविशेषः अस्ति यः ऊर्जानिर्माणेन सह भविष्याय नूतनमिन्धनमपि स्वयमेव उत्पादयति। सखायः, मया 24-22-शततमवर्षस्य मार्च मासस्य सः कालः अपि स्मर्यते, यदाहं कलपक्कमस्थले अस्य प्रतिकर्तुः केन्द्रीयभारणस्य साक्षी अभवम्। अहं तान् सर्वान् वर्धापनं प्रेषयामि ये भारतस्य परमाणु कार्यक्रमे स्वबहुमूल्यं योगदानं कृतवन्तः। देशवासिनां जीवनं श्रेष्ठतरं सुकरतरं च कर्तुं तेषामयं प्रयासः नितरां प्रशंसनीयः अस्ति। अनेन विकसित भारतस्य अस्माकं संकल्पः अपि नूतनया ऊर्जया समन्वितः भविष्यति। मम प्रियाः देशवासिनः, अद्य मन की बात इत्यस्मिन् अहं तादृश्याः शक्तेः विषये वक्तुमिच्छामि या अदृश्यास्ति, किन्तु यस्याः विना अस्माकं जीवनम् एकक्षणमपि न चलेत्। एषैव शक्तिः भारतं प्रगत्याः मार्गे अग्रे नयति। एषास्ति अस्माकं पवनशक्तिरिति। अस्माकं प्राचीनग्रन्थेषु उक्तमस्ति, वायुर्वा इति व्यष्टिः, वायुर्वै समष्टिः। अर्थात् वायुः केवलं तत्त्वमेव नास्ति, एषः जीवनस्य ऊर्जास्ति, एषः समष्टेः शक्तिरस्ति। सखायः, अद्य एषैव पवनशक्तिः भारतदेशस्य विकासस्य नूतनां कथां रचयति। सम्प्रतमेव भारतेन पवनशक्तौ मन्ये विण्ड् एनर्जी क्षेत्रे महती उपलब्धिः अर्जिता। अथ च इदानीं भारतस्य पवनशक्ति उत्पादन क्षमता 56 गीगावाट् इत्यतोपि अधिका जाता। विगते एकस्मिन् वर्षे एव प्रायः 6 गीगावाट् परिमिता नूतना क्षमता योजिता अस्ति। पवनोर्जा क्षेत्रे भारतं तीव्रगत्या वर्धते, सम्पूर्णं विश्वं च अस्मानेव पश्यन्नस्ति। सखायः, अद्य पवनोर्जा क्षमतायां भारतं विश्वपटले 4थं स्थानमलङ्करोति। एतत्तु अस्माकम् अभियन्त्रीणां श्रमः, यूनां च परिश्रमः, देशस्य सम्मिलित इच्छाशक्तेः प्रतीको वर्तते। सखायः, गुजरात, तमिलनाडु, महाराष्ट्र, राजस्थानादीनि देशस्य अनेकानि राज्यानि अस्मिन् क्षेत्रे स्वकीयं प्रामुख्यं भजन्ते। गुजरात राज्यस्य कच्छ, पाटन, बनासकांठा प्रभृतयः प्रदेशाः यत्र पूर्वं केवलं मरुभूमिः दृश्यते स्म, अद्य तत्र महन्ति नवीकरणीय ऊर्जा उद्यानानि निर्मीयन्ते। अनेन युवानः लाभान्विताः भवन्ति, नूतनाः अवसराः सृज्यन्ते, नूतनानां कौशलानां विकासः जायते, आजीविकायाश्च नूतनाः मार्गाः उद्घाट्यन्ते।
सखायः भारतदेशस्य विकासाय सौरोर्जा पवनोर्जा च अत्यावश्यकौ। न खलु इयं केवलं पर्यावरणस्य कथा, इयम् अस्माकं भविष्यस्यापि सुरक्षास्ति। अस्मिन् अस्माकं सर्वेषां भूमिका वर्तते। अस्माभिः विद्युत् संरक्षणीया, स्वच्छां च ऊर्जां स्वीकर्तव्या। देशेषु प्रत्येकस्तरेषु एतादृक् प्रयासः आवश्यकः, यतो हि अनेनैव महत् परिवर्तनमागच्छति। सखायः मे मासस्य आरम्भः एकेन पवित्रेण अवसरेण प्रारभ्यते। कतिपय दिनेषु एव वयं बुद्धपूर्णिमाम् आचरिष्यामः। अहं सर्वेभ्यः देशवासिभ्यः अग्रिमाः शुभकामनाः प्रददामि। भगवतः गौतमबुद्धस्य जीवनसन्देशः अद्यापि तथैव प्रासङ्गिकतां भजते। तेन वयं शिक्षिताः स्मः यत् शान्तिः अस्माकं अन्तस्तलादेव आरभते, तथा च स्वस्मिन् विजयः एव महत्तमो विजयो वर्तते। अद्य संसारः यादृशं क्लेशमनुभवति, यादृशान् च संघर्षान् कुरुते, सम्प्रति बुद्धस्य विचाराः इतोपि महनीयाः जाताः। सखायः दक्षिणामेरिकायाः चिली देशे एका संस्था भगवतो बुद्धस्य विचारान् प्रसारयति। लद्दाखोत्पन्नस्य ड्रबपून् ओज्जर रिन्पोचे महोदयस्य मार्गदर्शने एतत् कार्यं प्रचलति। इयं संस्था मानवजीवनेन समं ध्यानं करुणां च संयोजयति। कोची गुआजोपत्यकायां निर्मितः स्तूपः जनेभ्यः शान्तिप्रदायकः। भारतस्य एषा प्राचीना धारा आविश्वं वहति इति वस्तुतः गौरवस्य विषयः। दूरस्थाः जनाः अपि अनेन युज्यन्ते। सखायः बौद्ध परम्परा अस्मान् प्रकृत्या सह संयोजनमपि शिक्षयति। भगवता बुद्धेन एकं वृक्षमधः ज्ञानं लब्धम्। प्रकृतिः अस्माकं जीवनस्य अभिन्नमङ्गं वर्तते। देशेऽपि एतादृशाः प्रयासाः क्रियमाणाः सन्ति। कर्णाटकस्थः कर्मा बौद्धमठमस्य उत्तमम् उदाहरणमस्ति। एतन्मठं 100 एकड़ परिमिते क्षेत्रे व्याप्तं सत् एकं जीवन्तं वनमस्ति। अस्मिन् वने 700 संख्यातः अधिकाः देशजाः वृक्षाः संरक्षिताः सन्ति। सखायः बुद्धस्य सन्देशाः न केवलम् अतीतस्य विषयः, ते तु अद्यापि प्रासङ्गिकाः भविष्यति च अनिवार्यत्वं भजन्ति। बुद्धपूर्णिमायाः अयम् अवसरः अस्मान् प्रचोदयति। वयं स्वजीवने शान्तिं वर्धयामः, करुणाम् अङ्गीकुर्मः, सामञ्जस्येन च अग्रे सरामः। मम प्रियाः देशवासिनः, भवन्तः सर्वे जानन्ति यत् अस्माकं देशे जनवरी मासस्य 23 दिनाङ्कतः अर्थात् नेताजी सुभाषस्य जयन्त्याः 30 दिनाङ्कम् अर्थात् गान्धी महोदयस्य पुण्यतिथिं यावत् गणतन्त्र महोत्सवः आयोज्यते। अस्यैव महोत्सवस्य मुख्यमङ्गं बीटिंग रिट्रीट इति भवति। अद्य अहं बीटिंग रिट्रीट इति विषये भवद्भिः सह चर्चां करोमि इति महत्वपूर्णः कश्चन विषयः। सखायः भवद्भिः दृष्टं स्यात् यदयं समारोहः विविध संगीत समूहानां विविध संगीत परम्परां प्रदर्शयति। विगतेषु कतिपय वर्षेषु अस्मिन् समारोहे भारतीय संगीतस्य समावेशः वर्धितो वर्तते। एतच्च देशवासिभ्यः अधिकं च रोचते। एतद्वर्षीयः बीटिंग रिट्रीट समारोहः अपि अतीव स्मर्तव्यः आसीत्। अस्मिन् वर्षे जलस्थल वायुसेनायाः तथा च CAPF दलानां वाद्यवृन्दैः अतीव मनोहारी प्रस्तुतिः प्रदत्ता। सखायः उत्कृष्ट संगीतेन सह जीवंत संरचनानाम् एषः कार्यक्रमः सर्वेषां ध्यानम् आकर्षति। वायुसेना वाद्यवृन्देन सिन्दूर इति संरचना कृता, नौसेना वाद्यवृन्देन मत्स्य यन्त्र इति संरचना कृता, तथैव थलसेना वाद्यवृन्दस्य प्रस्तुतौ वन्दे मातरम् इत्यस्य 50 वर्षाणि क्रिकेट् क्रीडायां भारतस्य साफल्यं च प्रदर्शितम्। सखायः बीटिंग रिट्रीट इत्यस्य समाप्तेरनन्तरम् एषः सर्वः परिश्रमः, एषा उपलब्धिश्च शनैः अदृश्या भवति स्म। परमिदानीम् एतस्मिन् विषये अतीव उत्तमः प्रयासः कृतः अस्ति। बीटिंग रिट्रीट इत्यस्य सङ्गीतं प्रथमवारं वेब्स् OTT इत्यत्रापि उपलब्धमस्ति। आगामि समये एतत् अन्यमञ्चेष्वपि उपलब्धं भविष्यति। भवन्तः इदम् अवश्यं शृण्वन्तु। भवद्भ्यः स्वस्य सशस्त्रबलेषु तेषां परम्परासु च अतीव गर्वः भविष्यति। सखायः
गतेषु केषुचित् वर्षेषु देशस्य विभिन्नेभ्यः भागेभ्यः प्रकृतिसंरक्षणस्य प्रेरकाः कथाः सम्मुखमागताः सन्ति। एताः कथाः अस्मभ्यम् आशां यच्छन्ति, गर्वेण च पूरयन्ति। अहं मन की बात इति कार्यक्रमस्य श्रोतृभ्यः कानिचित् उदाहरणानि निवेदयितुमिच्छामि। एतानि श्रुत्वा भवतां मनः प्रसन्नं भविष्यति। आदौ कच्छ मरुभूमेः वार्ता। वर्षायाः समाप्तौ एव अत्रत्या भूमिः जीवन्ती भवति। प्रतिवर्षं लक्षाधिकाः फ्लेमिंगो पक्षिणः अत्र समायान्ति। सम्पूर्णः प्रदेशः पाटलवर्णेन रञ्जितो भवति। अतः अयं फ्लेमिंगो सिटी इति कथ्यते। एतेन पक्षिणः अत्रैव नीडानि निर्मान्ति, स्वशावकान् च पोषयन्ति। कच्छ प्रदेशस्य जनाः इमानि लाखाजी महोदयस्य वरयात्रिणः इति वदन्ति। अधुना लाखाजी महोदयस्य एते वरयात्रिणः कच्छ प्रदेशे पर्यावरण संरक्षणस्य अतीव सुन्दराः प्रतीकाः सञ्जाताः सन्ति। सखायः द्वितीया कथा मनुष्याणां वन्यजीवानां च सहयोगस्य अस्ति। एषा च उत्तरप्रदेशात् अस्ति। अत्रत्येषु उपत्यकाक्षेत्रेषु सस्यकाले गजानां समूहाः ग्रामं प्रति आगच्छन्ति। अनेन संघर्षस्य आशंका वर्धते, किन्तु अधुना उत्तरप्रदेशे अपि गजमित्रसदृशाः प्रयासाः समारब्धाः सन्ति। ग्रामस्य जनाः एव समूहं निर्माय गजेषु दृष्टिं स्थापयन्ति। ते यथा समयमेव जनान् सतर्कान् कुर्वन्ति। अनेन संघर्षः न्यूनो भवति, जनेषु च विश्वासो वर्धते। सखायः मध्यभारतादपि एका उत्तमा वार्ता आगता अस्ति। छत्तीसगढ़ राज्ये ब्लैक बक अर्थात् कृष्णमृगाः पुनः दृश्यन्ते। एकस्मिन् समये एतेषां संख्या अतीव न्यूना जाता आसीत्, किन्तु अनारतं प्रयासाः अभवन्, संरक्षणं च वर्धितम्। अद्य एते पुनः मुक्तेषु क्षेत्रेषु धावन्तः दृश्यन्ते। एतदस्माकं विलुप्तायमानायाः परम्परायाः प्रत्यावर्तनमस्ति। एतादृशी एव आशा ग्रेट इंडियन बस्टर्ड अर्थात् गोडावण पक्षिणां संरक्षणे अपि दृश्यते। असौ पक्षी अस्माकं मरुस्थलक्षेत्राणां परिचयः भवति स्म, किन्तु एकस्मिन् समये अस्य संख्या अतीव न्यूना अवशिष्टा आसीत्। स्थितिः एतादृशी आसीत् यत् एषः पक्षी लुप्तप्रायः जातः आसीत्, किन्तु अधुना अस्य संरक्षणाय महदभियानं प्रचलति। वैज्ञानिकाः उपायाः आश्रियन्ते, प्रजनन केन्द्राणि निर्मितानि सन्ति। अधुना च नूतन जीवनस्य आरम्भो दृश्यते। सखायः प्रकृतिः मानवश्च भिन्नौ न स्तः, वयं परस्परं सहचराः स्मः। यदा वयं प्रकृतिमवगच्छामः, तस्याः सम्मानं कुर्मः, तया सह मिलित्वा च चलामः, तदा परिवर्तनं स्पष्टं दृश्यते। अद्य एतदेव परिवर्तनं देशस्य प्रतिदिशं नूतनाशा भूत्वा सम्मुखमागच्छति। मम प्रियाः देशवासिनः, पूर्वोत्तरक्षेत्रमस्माकं कृते अष्टलक्ष्मी अस्ति। अत्र प्रभूताः प्रतिभाः सन्ति। अथ पूर्वोत्तरक्षेत्रस्य प्राकृतिक सौन्दर्यमपि सर्वेषां ध्यानमाकर्षयति। मन की बात इत्येतस्मिन् कार्यक्रमेऽपि वयं बहुधा पूर्वोत्तरक्षेत्रवासिनाम् उपलब्धीनां चर्चां कुर्मः एव। अद्य एतादृश्याः एव कस्याश्चित् उपलब्धेः चर्चामहं करोमि। सा च अस्ति बैम्बू सेक्टर अर्थात् वंश कृषि क्षेत्रे पूर्वोत्तरक्षेत्रस्य सफलता इति। सखायः येन पुराभारः कष्टं वा अनुभूयते स्म, तेन अधुना वृत्त्युद्योग नवाचारेभ्यः नूतना गतिः प्रदत्तास्ति। अस्माकं मातारः भगिन्यश्च एतस्मिन् क्रमे अतिमात्रं लाभार्थिन्यः सन्ति। भवन्तः एतद् ज्ञात्वा आश्चर्यान्विताः भवेयुः यत् वंश परिभाषा परिवर्तनमात्रेण कियत् बृहत् परिवर्तनमागतम्। सखायः आंग्ल शासकानां विध्यनुसारं वंशाः वृक्षरूपेण परिभाषिताः आसन्। तत्सम्बद्धाश्च नियमाः अत्यन्तं कठोराः आसन्। कुत्रचित् वंशानां नयनमपि कष्टकरं भवति स्म। एतस्यां स्थित्याम् अत्रत्याः निवासिनः वंशसम्बद्धेभ्यः उद्योगेभ्यः कालक्रमेण दूरं गताः। सखायः 1720तमे वर्षे विधौ परिवर्तनं विधाय वयं वंशान् वृक्षवर्गात् बहिः कृतवन्तः, यस्य परिणामाः सर्वेषां समक्षं सन्ति।
अद्यत्वे समग्रेपि पूर्वोत्तर क्षेत्रे बैम्बू सेक्टर अर्थात वंश संबद्धं क्षेत्रं पुष्पितं पल्लवितं च भवति। जनाः सततं नवाचारं समाचर्य अस्मिन् सन्दर्भे अभिवृद्धिं कुर्वन्तः सन्ति। सखायः त्रिपुरा राज्यस्य गोमती जनपदस्य बिजॉय सूत्रधारस्य अथ त्रिपुरा राज्यस्य दक्षिणवर्तिनि भागे वास्तव्यस्य प्रदीप चक्रवर्तिनः एव चर्चां कुर्मः। एतौ नूतनं विधिमेतम् आत्मने अवसरत्वेन अपश्यताम्। ततः एताभ्यां स्वकार्ये प्रविधि प्रयोगः समारब्धः। अधुना एतौ पूर्वापेक्षया इतोपि उत्तमतया अधिकानां च वंशानाम् उत्पादान् निर्मातः। नागालैंड राज्यस्य दीमापुरे अथ समीपवर्ति क्षेत्रेषु एतादृशाः अनेके स्वयंसेवी समूहाः सन्ति ये वंश संबद्धेषु भोज्योत्पादेषु विविधदृशा वर्धनं कृतवन्तः। तत्र खोरोलो क्रिएटिव क्राफ्ट इत्येतादृशानि दलानि अपि सन्ति यानि वंशनिर्मितासु गृहसामग्रीषु हस्तशिल्पेषु च कार्यं कुर्वन्ति। सखायः मिजोरम राज्यस्य मामित जनपदे एतादृशानि दलानि सन्ति यानि वंश संबद्धं टिश्यू कल्चर इत्येतस्मिन् अथ पॉली हाउस मैनेजमेंट इत्येतस्मिन् च कार्यं कुर्वन्ति। सिक्किम राज्यस्य गैंगटोकम निकषा लेगस्टल बैम्बू एंटरप्राइज टीम इत्येतस्य दलस्य विषयेपि अहं सूचितः। एषः गणः वंशेभ्यः हस्तशिल्पानि, सुगन्धियुत धूम्रवर्तिकाः, गृहोपस्कराः, अन्तः सज्जा सामग्रीश्च निर्माति। सखायः अहमत्र कतिपयानि उदाहरणानि उपस्थापितवान्। देशे वंशक्षेत्रगत सफलतायाः एषा सूची अत्यन्तं दीर्घा अस्ति। अहं भवतः सर्वान् प्रति आग्रहं करोमि यत् पूर्वोत्तर क्षेत्र निर्मितं कमपि एकं वंश निर्मितम् उत्पादम् अवश्यं क्रीणन्तु। भवन्तः उपायन रूपेण अपि एतम् उत्पादं दातुं शक्नुवन्ति। भवतामेतेन प्रयासेन ते जनाः उत्साहान्विताः भवेयुः ये वंशैः उत्पादानां निर्माणक्रमे महत् स्वेदं जनयन्ति। मम प्रियाः देशवासिनः, तीव्रगत्या परिवर्तमाने एकस्मिन् काले प्रविधिः अस्माकं जीवनस्य विशिष्टः अङ्गभूतः जातः। अद्यत्वे वयम् आत्मनः अतीतं वर्तमानेन योजनक्रमे अपि प्रविधेः अद्भुतं प्रयोगं पश्यामः। एतस्यां दिशि अनतिचिरमेव एतादृशः विस्तरः जातः येन शिक्षा जगतः इतिहासे रुचिमन्तश्च जनाः अत्यन्तं प्रसन्नाः अभवन्। सखायः कतिपयेभ्यः दिनेभ्यः पूर्वमेव भारतीय राष्ट्रियाभिलेखागारेण एकस्मिन् विशिष्टे पटले अद्भुतः सूचना संग्रहः आरोपितः। अनया संस्थया 20 कोट्यधिकानाम् अमूल्यानां प्रपत्राणाम् आङ्किकीकरणं विधाय तानि प्रपत्राणि सर्वेभ्यः उपलब्धानि कृतानि। एतेषु बहूनि अत्यन्तं रुचिकराणि सन्ति। 7म शताब्दस्य गिलगित् पाण्डुलिपयः भोजपत्रे अंकितानि सन्ति। अत्र 8म शताब्दस्य एकं रोचक ग्रन्थं श्रीभुवालयमपि भवन्तः द्रक्ष्यन्ति। अंकेषु आधृतः एषः ग्रन्थः जालरूपमस्ति। रानी लक्ष्मीबाई इत्यनया सम्बद्धानि विशिष्टानि पत्राणि अपि भवन्तः अत्र द्रष्टुं शक्नुवन्ति। एतैः 785-अष्टादशशततमे वर्षे तया स्वीकृतानां कतिपय निर्णयानाम् अभिज्ञानं भवति। सहैव तस्याः पराक्रमस्य अपि निदर्शनं भवति। ये जनाः नेताजी सुभाष वर्यस्य विशेष प्रशंसकाः सन्ति तेभ्यः अत्र नेतृवर्यस्य जीवनेन, आजाद हिंद फौज इत्यनेन अथ तद्भाषणैः सम्बद्धानि प्रपत्राणि अपि उपलब्धानि सन्ति। भवन्तः पंडित मदन मोहन मालवीय वर्येण सम्बद्धानि अनेकानि प्रपत्राणि अपि अत्र प्राप्नुयुः। एतेषु बनारस हिंदू विश्वविद्यालयस्य स्थापनया अथ हिंदी साहित्य सम्मेलनेन सम्बद्धानि प्रमुखानि विवरणानि सन्ति। अस्मत् संविधान सभा सम्बद्धानि अपि अनेकानि महत्वपूर्णानि प्रपत्राणि अपि अत्रैव उपलब्धानि सन्ति। अहं भवतः सर्वान् प्रति आग्रहं करोमि यत् भवन्तः www.abhilekh-patal.in इत्येतत् अन्तर्जालपुटम् अवश्यं पश्यन्तु। एतत् पटलं भवद्भ्यः इतिहास सम्बद्धम् अद्भुतम् अनुभवं कारयेत्। सखायः कल्पनां कुर्वन्तु, भवन्तः विश्वस्य सर्वाधिक प्रतिभाशाली जनानां मध्ये सन्ति। भवतां पार्श्वे गणितशास्त्रस्य अत्यन्तं कठिन प्रश्नाः सन्ति। तान् च समाधातुं समयः अस्ति केवलं 4.5 होराः यावत्, अर्थात्
समयः अत्यल्पः अथ स्पर्धा अन्ताराष्ट्रिया अतिकठिना च। एतादृश्यां स्थित्याम् उद्विग्नता स्वाभाविकतया भवति एव। परमेतासु परिस्थितिषु अस्माकं पुत्र्यः उत्कृष्टं प्रदर्शनं कृतवत्यः। एतस्य मासस्य आरम्भे फ्रांस देशस्य बोर्दो नगरे यूरोपियन गर्ल्स मैथमेटिकल ओलिम्पियाड इत्यस्य आयोजनं समभवत्। गणितशास्त्रे विशेष रुचिमतीभ्यः विद्यालय छात्राभ्यः एषा प्रमुखा विशिष्टा च प्रतियोगिता आसीत्। एषा हि विश्वे सर्वथा सम्मानितासु प्रतियोगितासु एका अस्ति। एतस्याम् ओलिम्पियाड इत्याख्यायां प्रतियोगितायाम् अस्माकं पुत्र्यः एतावता सर्वतः उत्कृष्टं प्रदर्शनं कृतम्। एतस्मिन् प्रतिभाशालिनीनां दले मम गर्वानुभूतिः अस्ति। एतस्मिन् मुम्बईतः श्रेया मुन्दरा, तिरुवनन्तपुरतः संजना चाको, चेन्नईतः शिवानी भरतकुमारः, कोलकातायाः श्रीमोयी बेरा च सम्मिलिताः आसन्। अस्माकं दलं विश्वे 6ठं स्थानं समार्जयत्। श्रेया सुवर्ण पदकं विजित्य इतिहासमरचयत्। संजना रजत पदकं, शिवानी च कांस्य पदकं स्वनां कृतवत्यौ। सखायः ओलिम्पियाड इत्येतदर्थं भारते या चयन प्रक्रिया अस्ति सा स्वयमेव अत्यन्तं कठिना अस्ति। एतस्याः विविध चरणात्मिकी चयन प्रक्रिया अस्ति, यस्यां क्रमशः क्षेत्र राज्य राष्ट्र स्तरेषु कठिनानि समाह्वानानि सम्मुखीकरणीयानि भवन्ति। एतस्य अनन्तरम् उत्कृष्ट प्रदर्शनकर्त्र्यः छात्र्याः मासात्मके गणितशास्त्र प्रशिक्षण वर्गे सम्मिलितानि भवन्ति। एषः वर्गः टाटा इंस्टीट्यूट ऑफ फंडामेंटल रिसर्च इत्यनेन संस्थानेन होमी भाभा सेंटर फॉर साइंस एजुकेशन इत्यत्र आयोज्यते। तत्रैव च वर्ग समाप्तौ दल निर्माणार्थं परीक्षणं भवति। तत्र कृतानां प्रस्तुतीनाम् आधारेण एव भारतीयस्य दलस्य चयनं विधीयते। सखायः प्रतिवर्षं सम्पूर्ण देशात् प्रायः 6 लाख छात्राः अस्मिन् गणितीय ओलिम्पियाड कार्यक्रमे भागं गृह्णन्ति। समयेन सह एषा संख्या निरन्तरं वर्धते। अर्थात् देशस्य पुत्रीणां मध्ये ओलिम्पियाड इत्यस्य एषा संस्कृतिः वेगेन लोकप्रिया भवति। एतासां प्रतिभावतीनां पुत्रीणां समर्थनं कर्तुमहं तासां पितरावपि प्रशंसामि। मम प्रियाः देशवासिनः, अस्माकं देशे अधुना एकमतीव महत्वपूर्णम् अभियानं प्रचलति, यस्य विषये प्रत्येकं भारतीयेन ज्ञातव्यमेव अस्ति। एतदस्ति जनगणनायाः अभियानम्। एषा विश्वस्य बृहत्तमा जनगणना अस्ति। सखायः ये जनाः पूर्वमेव एतादृश्या प्रक्रियया याताः सन्ति, एतस्मिन् वारे जनगणनायाः तेषाम् अनुभवः भिन्नो भविष्यति। जनगणना 27,200 इत्येतत् आङ्किकीकृतमस्ति। सर्वाः सूचनाः साक्षात् आङ्किकीकरण माध्यमेन पञ्जीकृताः भवन्ति। प्रतिगृहं गच्छतां कर्मचारिणां पार्श्वे दूरभाषतन्त्रांशः अस्ति। ते भवद्भिः सह वार्तालापं कृत्वा तस्मिन्नेव सूचनां पञ्जीकरिष्यन्ति। सखायः एतस्मिन् वारे जनगणनायां भवतां सहभागिता अपि सरला कृतास्ति। भवन्तः स्वयमपि स्वस्य सूचनां पञ्जीकर्तुं शक्नुवन्ति। कर्मचारिणः आगमनात् 15 दिनेभ्यः पूर्वं भवद्भ्यः सौविध्यमारप्स्यते। भवन्तः स्वसमयानुसारं सूचनां पूरयितुं शक्नुवन्ति। यदा भवन्तः प्रक्रियां पूर्णां कुर्वन्ति तदा भवद्भ्यः काचित् विशिष्टा परिचय संख्या प्राप्यते। एषा विशिष्ट परिचय संख्या भवतां दूरभाषयन्त्रे अथवा ईमेल इत्यत्र आगच्छति। पश्चात् यदा कर्मचारी भवतां गृहम् आगच्छति तदा भवन्तः एतामेव विशिष्ट परिचय संख्यां प्रदर्श्य सूचनायाः पुष्टिं कर्तुं शक्नुवन्ति। अनेन पुनः सूचनां दातुम् आवश्यकता न भवति। समयस्य अपि रक्षणं भवति, प्रक्रिया च सरला भवति। सखायः येषु राज्येषु स्वगणनायाः कार्यं पूर्णं जातमस्ति तत्र गणना कर्मचारिभिः गृहाणां सूचीकरणस्य कार्यमपि आरब्धमस्ति। इदानीं यावत् प्रायः 20,00,000 परिवाराणां भवन सूचीकरणस्य कार्यं पूर्णमपि जातम्। सखायः देशस्य जनगणना केवलं सर्वकारीयं कार्यं नास्ति। एषा अस्माकं सर्वेषां दायित्वमस्ति। भवतां सहभागिता अतीव आवश्यकी अस्ति। भवद्भिः दत्ता सूचना पूर्णतया सुरक्षिता भवति। एषा गुप्तरूपेण स्थाप्यते। आङ्किकी सुरक्षया सह एतत् सुरक्षितं क्रियते। आगच्छन्तु वयं सर्वे मिलित्वा अस्यां प्रक्रियायां भागं गृह्णीम। जनगणना 27,200 इत्येतां सफलां कुर्मः।
सखायः अस्माकं देशे खाद्यपेयानां परम्परा केवलं स्वादपर्यन्तं सीमिता नास्ति। अस्याः एव परम्परायाः एकः रोचकः अंशः अस्ति भारतस्य चीज इति। कतिपयदिनेभ्यः पूर्वं मया ट्वीट माध्यमेन एका सूचना प्रदत्ता आसीत्। ब्राजील देशे आयोजितायाम् एकस्याम् अन्ताराष्ट्रियायां चीज प्रतियोगितायां भारतीय चीज इत्यस्य ब्राण्डद्वयम् इत्येताभ्यां प्रतिष्ठितौ पुरस्कारौ प्राप्तौ स्तः। अस्याः उपलब्धेः चर्चा सोशल मीडिया इत्यत्रापि प्रभूता अभवत्। अनेकाः जनाः माम् उक्तवन्तः यत् भारते चीज इत्यस्य या विविधता अस्ति तद्विषये अपि चर्चा करणीया। सखायः भारतस्य दुग्धोत्पादन क्षेत्रे महत् परिवर्तनम् आयाति। अस्मिन् क्षेत्रे मूल्यवर्धनम् इत्यनेन अस्माकं पारम्परिक स्वादाय एकः नूतनः परिचयः दत्तः अस्ति। अद्य भारतीयं चीज इति सम्पूर्णे विश्वे स्वस्थानं निर्माति। प्रातराशः भवतु, मध्याह्नभोजनं भवतु, रात्रिभोजनं वा, विश्वस्य स्थालिकासु भारतस्य स्वादः गच्छत्येव। जम्मू काश्मीरस्य कलारी चीज एव पश्यन्तु। एतत् काश्मीरस्य मोजेरेला इति कथ्यते। गुज्जर बकरवाल समुदायस्य जनाः वंशेभ्यः एतत् निर्मान्ति, खादन्ति च। तथैव सिक्किम राज्ये, अरुणाचल प्रदेशे, लद्दाख क्षेत्रे च छुरपि अतीव प्रसिद्धास्ति। पर्वतानां सरलता कोमलता च अस्य स्वादेपि अनुभूयते। अस्य चीज इत्यस्य विशेष वार्ता एषा अस्ति यत् एतत् याक् इत्यस्य दुग्धेन निर्मीयते। सखायः महाराष्ट्र गुजरात राज्ययोः टोपली नु पनीर यत् सुरती चीज इत्यपि कथ्यते तदपि स्वस्य एकं भिन्नं परिचयं स्थापयति। मया अत्र केवलं कानिचित् नामानि उक्तानि सन्ति, किन्तु अस्माकं देशे स्वादस्य एष संसारः अतीव व्यापकोऽस्ति। अद्य अस्यै परम्परायै नूतना शक्तिः प्राप्यते। अनेकाः भारतीयाः निगमाः अस्मिन् क्षेत्रे निवेशं कुर्वन्ति। आधुनिकी प्रौद्योगिकी आगच्छति, उत्तमं पुटकीकरणं भवति, अस्माकं च उत्पादाः विश्वमानकेन सह अग्रे गच्छन्ति। अस्यैव परिणामः अस्ति यत् भारतीयं चीज अधुना देशस्य सीमाभ्यः निर्गत्य विश्वस्य आपणान्, उपाहारगृहाणि च यावत् याति। अद्य वयं स्थानीयात् विश्वपर्यन्तं चर्चां कुर्मः। तत्र भारतीय चीज इत्यस्य उदाहरणमस्मभ्यम् अग्रिमां दिशां दर्शयति। मे विश्वासः अस्ति यत् भारतस्य स्वादः, भारतस्य परम्परा, भारतस्य च गुणवत्ता विश्वस्य जनेभ्यः एकं नूतनम् अनुभवं दास्यति। भारतेन च साकम् एकं नूतनं सम्बन्धम् अपि निर्मास्यति। मम प्रियाः देशवासिनः, अस्मिन् मासे देशस्य अनेक भागेषु नववर्ष सहिताः अनेके उत्सवाः आयोजिताः। कतिपय दिनानन्तरं मे मासस्य 9 दिवसे पच्चीशे बोईशाख इत्यस्य अवसरे वयं गुरुदेव टैगोर महोदयस्य जन्म जयन्तीम् आयोजयिष्यामः। गुरुदेवः बहु आयामि व्यक्तित्वस्य धनी आसीत्। स एकः महान् लेखकः, विचारकश्च तु आसीदेव। तेन अनेकेभ्यः प्रसिद्ध संस्थानेभ्यः अपि आकारः दत्तः। गुरुदेव टैगोर महोदयः जनानां कृते तादृशानाम् उद्योगानां पक्षधरः आसीत् येषु स्थायी आजीविका प्राप्त्या सहैव ग्रामाणामपि कल्याणं भवेत्। तस्य रवीन्द्र संगीतस्य प्रभावः अद्यापि सम्पूर्णे विश्वे विद्यमानः अस्ति। मे शान्ति निकेतनस्य यात्राः अविस्मरणीयाः एव। एतत् तदेव संस्थानमस्ति यत् तेन पूर्ण समर्पण भावेन सिक्तं, रक्षितं च आसीत्। तस्मै एकवारं पुनः मम विनम्रा श्रद्धाञ्जलिः। सखायः मे मासः 57-अधिक-1800 वर्षस्य प्रथम स्वतन्त्रता संग्रामस्य स्मरणमपि कारयति। अहं मातुः भारत्याः सर्वाः वीरसन्ततीः नमामि याभिः जनेषु देशभक्तेः भावना जागृता आसीत्। एषः समयः विद्यालयीय बालानाम् अवकाशस्य अपि भवति। मम आग्रहः अस्ति यत् ते स्व अवकाशानां पूर्णम् आनन्दं स्वीकुर्युः, किमपि नूतनं शिक्षितुं च प्रयासं कुर्युः। ग्रीष्मस्य अस्मिन् ऋतौ भवन्तः सर्वे स्वस्वास्थ्यस्य अपि पूर्णं ध्यानं रक्षन्तु। आगामि मासे भवद्भिः सह पुनः मेलनं भविष्यति, कैश्चित् नूतन विषयैः सह, देशवासिनां काभिश्चन नूतनोपलब्धिभिः सह। अतीव धन्यवादः। अभी आप माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद सुन रहे थे। ये कार्यक्रम आकाशवाणी के दिल्ली केंद्र से प्रसारित किया गया।